ॐ अस्मद्गुरुभ्यो नमः। आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शिरसा नमामि। జై శ్రీమన్నారాయణ. మన సుందరకాండ 68 సర్గలు నిన్నటితో మనం పూర్తి చేసుకున్నాము. పూర్తి అయిన తర్వాత పఠించవలసినటువంటి ముగింపు సందర్భంలో పఠించాల్సినటువంటి సర్గలు 5 ఉన్నాయి. అవి మొదటిది నాగపాశ విమోచన సర్గ. ఈ సర్గను మనం ఇవాళ అనుసంధానం చేసుకుందాం. ఇది చాలా ప్రభావవంతమైంది. ఇంద్రజిత్తు రామలక్ష్మణులపైన నాగాస్త్రాన్ని ప్రయోగం చేసినప్పుడు ఆ నాగాస్త్రం చేత బంధింపబడ్డారు రామలక్ష్మణులు. వాటి చేత విడిపించుకోలేక మూర్ఛిల్లటం జరిగింది. ఆ సందర్భంలో గరుత్మంతుడు వచ్చి రామలక్ష్మణులకి ఈ నాగపాశాన్ని నుంచి విమోచన కలిగించడం జరిగింది. ఆ వృత్తాంతాన్ని తెలిపేటువంటిదే ఈ నాగపాశ విమోచన సర్గ. దీన్ని ఎవరైతే నిత్యం పఠిస్తామో లేదా శ్రవణం చేస్తామో వారికి ఎలాంటి దోషాలు ఉన్నా కూడా, ఎలాంటి కష్టాలు ఉన్నా కూడా, నాగదోషాలు ఉన్నటువంటి వాళ్ళు తప్పకుండా ఈ సర్గను పఠించినట్లయితే వారికి ఆ దోషాలు తొలగిపోతాయి అని విశ్వాసం. కనుక శ్రద్ధగా ఈ సర్గను అనుసంధానం చేద్దాం. ప్రతిరోజు 21 రోజుల పాటు వింటే ఎలాంటి దోషాలైనా కాలసర్ప దోషాలు సహితంగా తొలగించగలిగేటువంటి శక్తి ఈ నాగపాశ విమోచన సర్గకుంది. కనుక దీన్ని శ్రద్ధతో అనుసంధానం చేద్దాం. జయ శ్రీమన్నారాయణ. అధ నాగపాశ విమోచన సర్గ. అధోవాచ మహాతేజ హరిరాజో మహాబలః కిమియం వ్యధితా సేనా మూఢవాతేవ నౌర్జలే సుగ్రీవస్య వచ శ్రుత్వా వాలిపుత్రోऽంగదో బ్రవీత్ నత్వం పశ్యసి రామం చ లక్ష్మణం చ మహాబలం శరజాలాచితౌ వీరా ఉభౌ దశరథాత్మజౌ శరతల్పే మహాత్మానౌ శయానౌ రుధిరోక్షితౌ. అథాబ్రవీద్వా నరేంద్ర సుగ్రీవః పుత్రమంగదం నానిమిత్తమిదం మన్యే భవితవ్యం భయేన తు విషన్నవదనాహ్యేతే త్యక్తప్రహరణాదిశః ప్రలాపయంతి హరయస్తత్ర ఆదత్ఫుల్లలోచనాః అన్యోన్యస్య న లజ్జం తే న దీక్ష్యంతే పృష్ఠతః విప్రకర్షంతి హరయः స్త్రాసాదుత్ఫుల్లలోచనాः. ఏతస్మిన్నంతరే వీరో గదాపాణిర్విభీషణः సుగ్రీవం వర్ధయామాస రాఘవం చ నిరీక్షత. విభీషణం తం సుగ్రీవో దృష్ట్వా వానరభీషణం వృక్షరాజం సమీపస్థం జాంబవంతమువాచః. విభీషణోయం సంప్రాప్తోయం దృష్ట్వా వానరర్షభాः విద్రవంతి పరిత్రాస్తా రావణాత్మజాశంకయా. శీఘ్రమేతాన్ సుసంత్రస్తాన్ బహుధా విప్రధావితాన్ పర్యవస్థాపయాఖ్యాహి విభీషణముపస్థితం. సుగ్రీవేణైవ ముక్తస్థో జాంబవానుక్షపార్థివः వానరాన్ సాన్త్వయామాస సన్నిరుధ్య ప్రధావతः. తే నివృత్తా పునర్సర్వే వానరాస్త్యక్తసంభ్రమాः వృక్షరాజవచः శ్రుత్వా తం చ దృష్ట్వా విభీషణం. విభీషణస్తు రామస్య దృష్ట్వా గాత్రం సరైశ్చితం. లక్ష్మణస్య చ ధర్మాత్మా భవో వైవ్యదితేంద్రియः. జలక్లిన్నేన హస్తేన తయోర్నేత్రే ప్రముజ్య చ శోకసంపీడితమనా రురోద విలలాప చ. ఇమౌ తౌ సత్వసంపన్నౌ విక్రాంతౌ ప్రియసంయుగౌ ఇమామవస్థాం గమితౌ రాక్షసైః కోటయోధిభిः. भ्रातृः पुत्रेण मेतेन दुष्पुत्रेण दुरात्मना राक्षस्या जिह्मया बुद्ध्वा चलिता वृजुर्विक्रमौ सरैरिमाबलं विद्धौ रुधिरेण समुक्षितौ वसुधायाभिभो सुप्तौ दृश्येते शल्यकाविव ययोर्वीर्यमुपाश्रित्य प्रतिष्ठा काङ्क्षिता मया तावुभौ देहनाशाय प्रसुप्तौ पुरुषर्षभौ जीवन्नद्य विपन्नोऽस्मि नष्टराज्यमनोरथः प्राप्तप्रतिज्ञश्च रिपुः सकामो रावणः कृतः। एवं विलपमानं तं परिष्वज्य विभीषणम् सुग्रीवसत्त्वसम्पन्नो हरिराजो ब्रवीदिदम् राज्यं प्राप्स्यसि धर्मज्ञा लङ्कायां नात्र संशयः। रावणः सह पुत्रेण स्वकामं नेह लप्स्यते। न रुजा पीडिता बेटा उभौ राघवलक्ष्मणौ त्यक्त्वा मोहं वधिष्येते सगणं रावणं रणे। तमेवं सान्तयित्वा तु समाश्वास च राक्षसम् सुषेणं स्वसुरं पार्श्वे सुग्रीवस्तमुवाचः। सह शूरैर्हरिगणैर्लब्धसंज्ञावरिन्दमौ गच्छत्वं भ्रातरौ गृह्य किष्किन्धां रामलक्ष्मणौ। अहं तु रावणं हत्वा सपुत्रं सह बान्धवम् मैथिलीमानयिष्यामि शक्रो नष्टामिव श्रियम्। श्रुत्वैतद्वानरेन्द्रस्य सुषेणो वाक्यमब्रवीत् दैवासुरं महद्युद्धमनुभूतं सुदारुणम्। तदा स्मदानवा देवान् सरसंस्पर्शकोविदाः निजघ्नशस्त्रविदुषश्चारयन्तो मुहुर्मुहुः। तानार्तानष्टसंज्ञां च पराशुं च बृहस्पतिः विद्याभिर्मन्त्रयुक्ताभिः रोषधीभिश्चिकित्सितः। तान्यौषधान्यानयितुं क्षीरोदं यां तु सागरम् जवेन वानरा शीघ्रं सम्पादीपनसादयः। हरयस्तु विजानन्ति पार्वतीष्टापहौषधीः सञ्जीवकरणीं दिव्यां विशाल्यां देवनिर्मिताम्। चन्द्रश्च नाम द्रोणश्च क्षीरोदे सागरोत्तमे अमृतं यत्र मथितं तत्र ते परमौषधी। ते तत्र निहिते देव्यैः पर्वते परमौषधी। अयं वायुसुतो राजन् हनुमां तत्र गच्छतु। एतस्मिन्नन्तरे वायुर्मेघांशापि सविद्युतः पर्यस्य सागरे तोयं कम्पयन्निव मेदिनीम्। महता पक्षवातेन सर्वद्वीपमहाद्रुमाः निवेदर्भग्नविटपाः समूलालवलाम्भसी। अभवन् पन्नगासस्रा भोगिनस्तत्र वासिनः शीघ्रं सर्वाणि यादांसि जग्मुश्च लवणार्णवम्। ततो मुहूर्ताद्गरुडं वैनतेयं महाबलम् वानरा ददृशः सर्वे ज्वलन्तमिव पावकम्। तमागतमभिप्रेक्ष्य नागास्ते विप्रदद्रुवुः यैस्तौ सत्पुरुषौ बद्धौ शरभूतैर्महाबलैः। ततः सुपर्णः काकुस्तौ दृष्ट्वा प्रत्यभिनन्दितः विममर्श च पाणिभ्या मुखे चन्द्रसमप्रभे। वैनतेयेन सम्पृष्टौ स्तयोः संरुरुहुर्वणाः सुवर्णे च तनोः तयोरासु बभूवतुः। तेजो वीर्यं बलं शौर्य उत्साहस्य महागुणः प्रदर्शनं च बुद्धिश्च स्मृतिश्च द्विगुणं तयोः। तावुत्थाप्य महावीर्यौ गरुडो वासवोपमौ उभौ चे स्वसजे हृष्टो रामश्चैदमुवाचः। भवत्प्रसादात् व्यसनं रावणिप्रभवं महत्। आवाविह व्यतिक्रान्तौ पूर्ववद्बलिनौ कृतौ यथा तातं दशरथं यदाजं च पितामहं तथा भवन्तमासाद्य हृदयं मे प्रसीदति। को भवान् रूपसम्पन्नो दिव्यस्रगणुलेपनः वसानो विरजे वस्त्रे दिव्याभरणभूषितः। तमुवाच महातेजा वैनतेयो महाबलः पतत्रिराजः प्रीतात्मा हर्षपर्याकुलेक्षणः। अहं सखा ते काकुस्था प्रियः प्राणो बहिश्चरः गरुत्मानिह सम्प्राप्तो युवाभ्यां साह्यकारणात्। असुरा वा महावीर्या दानवा वा महाबलाः। सुरश्चापि स गन्धर्वाः पुरस्कृत्य शतक्रतुम् नियमं मोक्षयितुं शक्ता शरबन्धं सुदारुणम्। मायाबलादिन्द्रजिता निर्मितं क्रूरकर्मणा एते नागाः क्रार्दवेया श्रीक्षणदंष्टा विषोल्बणाः। रक्षो मायाप्रभावेन शरा भूत्वा तदाश्रिताः। सभाग्यश्चासि धर्मज्ञा रामः सत्यपराक्रम। लक्ष्मणेन सह भ्रात्रा समरे रिपुघातिना। इमं श्रुत्वा तु वृत्तान्तं त्वरमाणोऽहमागतः। सहसा युवयोः स्नेहात् सखित्वमनुपालयन्। मोक्षितौ च महाघोरादस्मात् सायकबन्धनात्। अप्रमादश्च कर्तव्यो युवाभ्यां नित्यमेव हि। प्रकृत्या राक्षसा सर्वे सङ्ग्रामे कोटयोधिनः। शूराणां शुद्धभावानां भवतामार्जवं बलम्। तन्न विश्वसितव्यं वो राक्षसाणां रणाजिरे। एतेनैवोपमानेन नित्यं जिह्माहि राक्षसाः। एवमुक्त्वा ततो रामं सुपर्णसुमहाबलः। परिष्वज्य सुहृद्स्निग्धः मा प्रष्टुमुपचक्रमे। सखे राघवधर्मज्ञा रिपूणामपि वत्सला। अभ्यनुज्ञातमिच्छामि गमिष्यामि यथागतम्। न च कौतूहलं कार्यं सखित्वं प्रति राघव। कृतकर्मारणे वीरा सखित्वमनवेप्स्यसि। बालवृद्धावशेषां तु लङ्कां कृत्वा सरोर्मिभिः। रावणं च रिपुं हत्वा सीतां समुपलप्स्यसे। इत्येवमुक्त्वा वचनं सुपर्णः शीघ्रविक्रमः। रामं च विरुजं कृत्वा मध्ये तेषामनौकसाम्। प्रदक्षिणं ततः कृत्वा परिष्वज्य च वीर्यवान्। जगामाकाशमाविश्य सुपर्णः पवनो यथा। विरुजौ राघवो दृष्ट्वा ततो वानरयूथपाः। सिंहनादां सदा नेदुर्लाङ्गूलान् दधुवस्तदा। ततो भेरी समाजग्मुर्मृदङ्गाश्चाप्यनादयन्। दद्मुः शङ्कान् सम्प्रहृष्टा क्ष्वेलन्त्यपि यथा पुरम्। आस्फोट्यास्फोट्य विक्रान्ता वानरा नगयोधिनः। द्रुमानुत्पाट्य विविधां शतसहस्रशः। विसृजन्तो महानादां त्रासयन्तो निशाचरान्। लङ्काद्वारन्युपाजग्मुर्योद्धुकामा प्लवङ्गमाः। ततस्तु भीमस्तुमुलो निनादो बभूव शाखामृगयूथपानाम्। क्षये निदाघस्य यथा घनानां नादस्सु भीमो न दतां निषीधे। ततस्तु भीमस्तुमुलो निनादो बभूव शाखामृगयूथपानाम्। क्षये निदाघस्य यथा घनानां नादस्सु भीमो न दतां निषीधे। इत्यार्षे श्रीमद् रामायणे वाल्मीकिये युद्धकाण्डे नागपाशविमोचनं नाम 50 सर्गः। आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। जय श्रीमन्नारायण।